व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने तत्र एतस्य सूत्रस्य व्याख्यानावसरे क्विलुगुपधात्वचं परनिर्ह्रासकुत्वेषूपसंख्यानम् इति वार्तिकम् आगतम्। तत्र क्वौ किमुदाहरणम् इति प्रसंगे भाष्यकारः इदं तर्हि लवमाचष्टे लवयति लवयतेः अप्रत्ययः लौः पौः स्थानिद्वात् णे रूढ न प्राप्नोति इत्युक्तवान्। एतस्य व्याख्यानमपि जातम् आसीत्, तथापि किञ्चित् उच्यते। अत्र लवमाचष्टे लवयति एवमेव पवम् आचष्टे पवयति तेन लवयति इति लौः पवयति इति पौः इति कथं सिद्ध्यति अत्र विचार्यते। अत्र लवम् आचष्टे इत्यत्र यदा णी प्रत्ययः भवति तर्हि अत्र लवयति पवयति इति रूपं जायते। लव शब्दात् पव शब्दात् अत्र णी प्रत्यय धावसंज्ञायां जातायां तत्र लकारादि कृते सति लवयति पवयति इति भवति। अनन्तरं यस्मात् तदा णी प्रत्ययः भवति तो णी प्रत्यये परे अत्र किं स्यात्, एकं सूत्रं वर्तते क्षवो सूडवनासिके इति सूत्रेण अत्र ऊठः प्राप्तिर्भवति। किन्तु अत्र यदा तत्र यः वकार घटकः अकारः उभयत्र तस्य भवसंज्ञायां जातायां तत्र यतोहि तत्र यस्य इति सूत्रेण तस्य अकारस्य लोपः भवति। तस्य चेत् अतस्थानिभावः क्रियते अचापरस्मिन्पूर्विधौ इति सूत्रेण। तदा अत्र छो सुडरनासिके इति सूत्रस्य णकारे अनुनासिके परे वकारस्य ऊठ न स्यात्। यदा अत्र ऊठ भवति ऊठि सति एतद् सूत्रेण वृद्धौ सत्यां पौ इति रूपं जायते। स्वादिकारे सति पौः लौः इति रूपं संजायते। तो अत्र स्थानभावात् अत्र अकारस्य व्यवधानात् तत्र ऊठ न भवितुमर्हति। अत्र उच्यते क्वौ लुप्तं न स्थानिभवति, अर्थात् क्युप् प्रत्ययस्य यत्र लोपः वर्तते तत्र स्थानिभावः न भवति इति भाष्यकारः प्रतिपादयते। अत्र दोषः नास्ति। उच्यते एवमपि न सिद्ध्यति, अर्थात् क्वौ लुप्तं प्रति न स्थानवति इति यदुच्यते तेनापि लौः पौः दोषः दत्तः, तस्य दोषस्य अत्र निवारणं न भवितुमर्हति। कथं? क्वौ णिलोपः णौ अकारलोपः। यतोहि क्युप् प्रत्यये परे णी प्रत्ययस्य लोपः भवति, अथ च णी प्रत्यये परे तत्र वकार घटकस्य अकारस्य लोपः भवति। तर्हि अत्र क्वौ लुप्तं क्वौ परे तत्र लोपः नास्ति अथवा क्युप् प्रत्यये तस्य लोपः नास्ति। अतः क्वौ लुप्तं न स्थानिवति इत्यस्य अत्र अयं विषयः येन भवति।
अपि तु णी परे अत्र वकार घटकस्य अकारस्य लोपः तर्हि तस्य स्थानोद्भावात् अत्र ऊठः प्राप्ति न भवितुमर्हति। अतः अयं दोषः जायते एव। भाष्यकारः कथयति नैष दोषः नैवं विज्ञाते कौ लुप्तं न स्थानिवति। कथं तर्हि कौ विधिं प्रति न स्थानिवति। तात्पर्यं किं? कौ लुप्तं प्रति न स्थानिवति इत्युच्यते तदा तत्र णी परे आकारस्य लोपस्य तत्र स्थानभावस्य प्राप्तिः भवितुमर्हति। किन्तु कौ विधिं प्रति न स्थानिवति इत्युच्यते चेत् तत्र अत्र क्युप् प्रत्ययस्य विधानं ण्यन्तात् जायते। तर्हि सर्वं यत् कार्यं तत्र कौ विधि विषयकं कार्यं वर्तते इति कृत्वा अत्र स्थानभावस्य निषेधः स्वयमेव भवति। अतः इदम् एतस्य क्विप् प्रत्ययस्य उदाहरणं न भवितुमर्हति इति तात्पर्यम् एतस्य विद्यते। इत्थम् अत्र क्युप् प्रत्ययस्य विधानविषयीया चर्चा सञ्जाता। लावयते लौ पावयते पौः एतस्यापि खण्डनम् अत्र जातम्, अर्थात् लू धातु पू धातु एवं लवमचाष्ट इत्यस्यापि खण्डनं जातम्। फलतः अत्र क्विप् प्रत्यय के विषय क्युप् प्रत्यये परे तत्र स्थानिभावस्य यः विषयः तस्य निषेधस्य यः विषयः सः निराकृतः। अधुना वर्तते लुक् विषये। यतो हि क्वि लुक् उपधात्व चङ् निरह्रास कृत्येषु उपसंख्यानम् इति पृथक्तया एतेषां गणना कृता वर्तते। अर्थात् न पदान्त द्विर्वचन इत्यादि सूत्रे एतेषामपि ग्रहणं करणीयम् इत्यर्थः। तत्र भाष्यकारः क्युप् प्रत्यय विषये स्थानिभाव निषेध विषयिणी या चर्चा तां निराकृतवान्। अधुना लुक् किम् उदाहरणम् इत्युच्यते। अर्थात् लुक् तत्र विषये तत्र स्थानिभावस्य निषेधः भवति न वा भवति अनेन सूत्रेण इति उच्यते। अत्र प्रयोगः दत्तः वर्तते बिम्बं बदरम् इति। अत्र बिम्बी इति शब्दः बदरी इति शब्दः वर्तते। बिम्बी इति शब्दः बदरी इति शब्दः। अत्र बिम्ब्याः विकारः बदर्याः विकारः इति विग्रहः। अत्र किं भवति? तो अत्र बिम्बी बदरी शब्दात् यतो हि बिम्बी तत्र बदरी शब्दः ङीष प्रत्ययान्तः वर्तते। ङीष प्रत्ययान्तत्वात् अत्र किं भवति? यत्र गौरादिभ्यश्च इति षिद्गौरादिभ्यश्च ङीष प्रत्ययः अत्र जायते। एकं सूत्रं वर्तते अनुदात्तेश्च। तो अनुदात्तेश्च इति सूत्रेण अत्र अय प्रत्ययः भवति। तो बिम्बी आ बदरी अ इत्यवस्थायाम् एकं सूत्रं वर्तते फले लुक्। तो फले लुक् इति सूत्रेण अत्र यतो हि बिम्बी शब्दः बदरी शब्दः फलवाची वर्तते इति कृत्वा फले लुक् इति सूत्रेण अत्र अय प्रत्ययस्य लोपः भवति। अनन्तरं लुक् तद्धित लुक् इति सूत्रेण ङीष प्रत्ययस्यापि लोपः भवति। तेन बिम्ब बदर इति शब्दात् अत्र स्वादिकारे के कृते सति बिम्बं बदरम् इति रूपम् एतस्य जायते। अत्र किं भवति? अत्र यत् ङीषः अत्र लुक् भवति तस्य स्थानोद्भावात् यस्येति च इति सूत्रेण अत्र बकार घटकस्य रकार घटकस्य आकारस्य लोपः स्यात्। तेन बिम्बं बदरम् इति रूपस्य सिद्धिर्न स्यात्। फलतः अत्र अयं दोषः। भाष्यकारः कथयति अत्र ङीषः लुक् वर्तते तस्य स्थानिभावेन यस्येति लोपः स्यात् इति वक्ति। तदा उच्यते अत्र न दोषः। यतो हि अत्र पुंवद्भावेनापि एतत् सिद्धम्। अर्थात् अत्र ङीष प्रत्ययस्य यः लोपः भवति तस्य विषये शंका न करणीया। अत्र पुंवद्भावेनैव तत्र स्यात्। तत्र प्रश्नः भवति केन सूत्रेण अत्र पुंवद्भावः भवति? तदा एकं सूत्रं वर्तते भाष्याढे तद्धितः। तो भाष्याढे तद्धितः इति सूत्रेण अत्र पुंवद्भावः स्यात्। अत्र च
तत्र कथम स्यात् यतोहि भाषित पुंस्कं पुंवद् भवति तदा उच्यते अत्र च भाषित पुंस्कं तम नाश्रीयते अर्थात भाष्यार्थे तदितः तदित्यत्र भाषित पुंस्कैसे पुंवद्भावः भवति इति न तत्र अभाषित पुंस्कत्वस्यापि तत्र पुंवद्भावः भवति इत्युच्यते। तदा उच्यते इदं तर्हि प्रयोजनम् आमलकम् अत्रापि आमलकी शब्दः वर्तते। आमलकी शब्दादपि अनुदात्तादेश्च इति सूत्रेण आमलक्याः विकारः इति विग्रहे अत्र तत्र नहीं अत्र तु मयट प्रत्यय अत्र आमलक शब्द वृद्ध वर्तते अतः अत्र वृद्धत्वात् अत्र आमलकी शब्दात् अत्र मयट प्रत्ययस्य प्राप्ति भवति। तत्र सूत्रं वर्तते मयट वैतयोर भाषायाम् अभक्ष्याच्छादनयोः इति सूत्रेण अत्र मयट प्रत्ययः भवति। तस्यापि तो यत्र फलवाची भवति अयं फले लुग् इति सूत्रेण मयटः लुग् भवति। ङीषः तत्र तेनैव सूत्रेण अर्थात् लुक् तद्धित् लुग् इति सूत्रेण लोपः भवति लुग् भवति। तेन आमलक इति शब्दः जायते। आमलक शब्दात् तत्र स्वादिकार्यस्य कृते सति आमलकम् इति रूपं जायते। अत्रापि तत्र मयटः विधानात् अत्र भव संज्ञा नैव जायते। भव संज्ञा भावात् अत्र लुक् न स्यात्। भाष्यकारः समादधाति अत्रापि न दोषः एतदपि नास्ति प्रयोजनं वक्षत्येतत् फले लुग् वचनानर्थक्यं प्रकृत्यन्तरत्वात्। अर्थात् फले लुग् वचन कथनं यद् वर्तते तत् अनर्थकं वर्तते। कथं प्रकृत्यन्तरात् तत् प्रकृतिः भिन्ना भवति इति कृत्वा अत्र न भवति। कैयटः एतस्य विषये सम्पादयति बिम्बवदरामलकादयः न यौगिकाः शब्दाः। एते शब्दाः यौगिकाः न सन्ति। क्यों कथं भूताः सन्ति एते विशिष्ट फल जातिवाचिनः एते सन्ति। अतः फले लुग् वचनानर्थक्यं प्रकृत्यन्तरत्वात् इति कथनं वर्तते। अत्र यौगिकत्वे वृक्ष सम्बन्धात् फले एतेषां स्थितिः स्यात् न पुनः फल सम्बन्धात् वृक्षे इत्यत्र विघ्नाः सम्भवात्। अतः अत्र विजातीयः एव अयं शब्दः वर्तते विशिष्ट फल जातिवाची इत्यर्थः। तर्हि अत्र न कश्चन दोषः अत्रापि। अग्रे तत्र अन्यत् समाधानं वदति इदं तर्हि पंचभिः पट्विभिः क्रीतः पंचपटुः दशपटुः। पंचभिः पट्विभिः क्रीतः अत्र पंचपटुः दशपटुः इति अत्र अर्हादिगणे एतस्य पाठं स्वीकृत्य अत्र ठक् प्रत्ययः भवति। तस्य अध्यर्धपूर्व इत्यादि सूत्रेण अत्र लुग् भवति। अथ च लुक् तद्धित् लुग् इति सूत्रेण अत्र ङीषः लुग् भवति। अनन्तरम् अत्र तत्र पटु शब्दात् तत्र ङीष् प्रत्ययः वर्तते। अने तत्र ङीषलो तत्र पंचपटु दशपटु इत्यत्र अत्र किं भवति यणादेशः अत्र पूर्वं न एवं तत्र पटु इति वर्तते पटु इ इत्यत्र तो पूर्वं यणादेशः स्यात् अनन्तरं ङीषः लुक् स्यात् तर्हि पटव इति स्यात्। अत्रोच्यते अंतरंगान विधिं बहुरंगो लुग् बाधते इति यणादेशः पूर्वं न प्रवर्तते कृते च लुकि तस्य स्थाने भवत्वात् यणः प्रसंगः भवितुमर्हति। अस्थानिवत् अतः अस्थानिवत्व निषेधः कथनीयः अत्र। एवं अत्र विचारः आयाति। तस्मिन् विषये भाष्यकारः समादधाति अत्र न चैद पुंवद्भावेनैव सिद्धम् अर्थात् अत्र पुंवद्भावः स्यात् तेनैव सिद्धं स्यात्। कथं पुंवद्भावः भाष्यार्थे तदिति पुंवद्भावः भवति। तदा उच्यते भस्य इत्युच्यते। अत्र भ संज्ञा कथं भवितुमर्हति यतोहि भ संज्ञा या भवति तर्हि यकारादिषु अजादिषु स्वादिषु सर्वनामस्थानेषु पूर्वस्य भव संज्ञा जायते। अत्र च
तत्र यकारादि अजादि प्रत्ययानासि यस्य तस्मिन् परे अत्र स्यात्। अतः अत्र कथम यजादित्वं स्यात् यतोहि अत्र प्रत्ययस्य लोपः संजातः वर्तते। तदा उच्यते प्रत्ययलोपे प्रत्ययलक्षणेन। तत्र ठक् प्रत्ययस्य तत्र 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 ठक् प्रत्ययं स्वीकृत्य स्थानभावेन अत्र यजादित्वमादाय तत्र भासंज्ञा कर्तुं शक्यते यदि विचारः आगच्छति कश्चन। तस्मिन् विषये भाष्यकारः वदति अत्र प्रत्ययलक्षणं न कर्तुं शक्यते। कथं? वर्णाश्रये नास्ति प्रत्ययलक्षणम्। अत्र वर्णाश्रय कार्यं वर्तते, अतः अत्र प्रत्ययलक्षणस्य प्रवृत्तिरेव न स्यात्। एवं तर्हि ठक् छशोश्च इत्येवं भविष्यति। अत्र उच्यते तत्र ठक् छशोश्च इत्येवं भविष्यति, अतः ठक् छश् प्रत्ययः तत्र मत्वा तथा कर्तुं शक्यते। तदा उच्यते ठक् छशोश्चेत्युच्यते न चात्र ठक् छसौ पश्यामः। अर्थात् यद्यपि ठक् प्रत्ययः छश् प्रत्ययः भवति तेन अजादित्वमादाय ठक् ठकारे स्थाने इकादेशः, एवं छश् प्रत्ययः छ इत्यत्र तत्र इ आदेशः, तर्हि तदा अजादित्वं यजादित्वमादाय तत्र तत्र भवसंज्ञा भवितुमर्हति इति कथनस्य आशयः। किन्तु भाष्यकारः कथयति ठक् छशोश्च इति भवान् कथयति तत्र न तु ठक् प्रत्ययः न तु छश् प्रत्ययः, तत्र उभयोः तत्र लुक् संजातः। तदा उच्यते प्रत्ययलक्षणेन तेषाम् आगमनं भवितुमर्हति। तदा उच्यते प्रत्ययलोपे प्रत्ययलक्षणं तस्य प्रवृत्तिः अत्र न स्यात् यतोहि अत्र लुक् जातः। न लुम्ता ngस्य इति सूत्रेण अत्र प्रत्ययलक्षणस्य प्रतिषेधः स्यात्। तदा उच्यते न खल्वप्ययम् अवश्यं ठगेव क्रीत प्रत्ययः, क्रीताद्यर्थः एव तद्धितः। अत्र एवम् अस्ति केवलं क्रीतार्थे एव ठग् न भवति, क्रीताद्यर्थः एव तद्धितः, अर्थात् क्रीतादि अनेके अर्थाः येषु तद्धित प्रत्ययः क्रियते। किं तर्हि अन्येऽपि तद्धिताः ये लुकं प्रयोजयन्ति। केच ते सन्ति पंचेन्द्राण्यो देवता अस्य इति पंचेन्द्रः पंचाग्निः दशाग्निः एवं तत्र पंच इंद्राण्यो देवता अस्य पंच अग्नयः देवताः यस्य दश अग्नयः देवताः अस्य। अत्र सास्य देवता इति सूत्रेण अत्र अण् प्रत्ययः प्रभवति। इंद्राणी शब्दात् तत्र अग्नि शब्दात् अत्र पंचेन्द्राणी शब्दात् पंचाग्नि शब्दात् दशाग्नि शब्दात्। अनन्तरं तत्र दिगोर्लग्नपत्ये इति तत्र लुक् भवति। ङेषः तत्र इंद्राणी इत्यत्र ङेषः लुक् तत्र लुक् तद्धित लुक् इति सूत्रेण भवति। अत्र किं जायते तत्र स्थानिवद्भात् ङेषः संयुक्तः अत्र आनुक् इंद्रियं वरुण इत्यादि सूत्रेण अत्र आनुक् प्रत्यय आनुगागमस्य स्थितिः स्यात्। एवं तत्र पंचाग्नयो अत्र देवता इत्यत्र पंचाग्नि इति ऐकारः अर्थात् तत्र ढक् अग्निर् ढक् इति ढक् प्रत्ययः स्यात्। तो एते दोषाः तत्र भवितुमर्हन्ति। तो तेषां वारणाय अत्र एतत् स्वीकरणीयम्। अर्थात् इदम् उदाहरणं तत्र लुकः भवितुम् अर्हति। एतत् तत्र जातम्। अधुना तत्र विचार्यते उपधात्ते किम् उदाहरणम्। यतोहि तस्मिन् वार्तिके तत्र यादृशः विचारः संजातः तत्र क्ति लुगुपधात् क्यू प्रत्यय विषये विचारः संजातः, लुक् विषये विचारः संजातः। अधुना तत्र उपधात्व विषय विचारः। उपधात्ते किम् उदाहरणम् अर्थात् उपधा विषये किम् उदाहरणं भवति इति प्रश्नः। भाष्यकारः कथयति पिपठीः इति उदाहरणं भवति। पिपीठिषति इति पिपठीः। अत्र पिपीठिषति इत्यत्र सन्नन्तात् तत्र पिपीठिस् इति शब्दात्
अत्र क्युप् प्रत्ययभूत सर्वपहार लोपे सति पिपीठी रूपं जायते। अत्र तत्र दीर्घा भवति। अत्र उबधाभूतस्य हलिच इति सूत्रेण तद्दिरतेन पिपीठी पिपीठीषौ पिपीठीषा इति रूपं जायते। अत्र उबधाभूतस्य इकारस्य अत्र दीर्घः जायते। इदम् उबधा उदाहरणम्। अत्र यः तत्र प्रत्ययः तस्य पिपठीष् इत्यतः घटकः आकारः यस्य तत्र लोपः भवति अदुब्धा इति सूत्रेण तस्य स्थानभावः चेत् अत्र स्यात् तर्हि उबधत्वाभावात् अत्र दीर्घः न भवितुमर्हति इति कृत्वा एतदुदाहरणं भवति। भाष्यकारः कथयति एतदुदाहरणं न भवितुमर्हति। कथं? यतोहि अत्र दीर्घविधिः वर्तते। न पदान् द्विर्वचन वरे यलोप स्वर सर्वा स्वसवर्णानुस्वार दीर्घं प्रत्यपि स्थानिभावस्य निषेधः भवति। अतः स्थानिभावः अत्र न भवितुमर्हति। तेन किं स्यात्? अत्र एतदुदाहरणं न भवितुमर्हति। अनेन स्पष्टं भवति। तर्हि उच्यते सौरी बलाका इत्यत्र सूर्य शब्दात् तत्र सौरी इति रूपं भवति। तत्र सूर्य शब्दात् तत्र यदा यकारस्य लोपः अत्र जायते अत्रापि तत्र कार्यं भवति सौर्यबलाका इत्यत्र। यकारस्य लोपः अत्र वर्तते। यकारस्य लोपस्य स्थानभावात् अत्र उबधा भूतं यत्र वृद्ध्यादिकार्यं तद् न भवितुमर्हति। तदा उच्यते अत्रापि न दोषः। कथं? यलोप विधिं प्रति न स्थानिवत् वरे यलोप अत्र न पदान्त सूत्र उक्तं वर्तते। तर्हि तत्रापि दोषः न भवति। अपरम् उदाहरणं ददाति भाष्यकारः। इदं तर्हि पारिखीयः। अत्र परिखा शब्दात् चतुरार्थिक अत्र अण् प्रत्ययः भवति। तेन पारिखे इति जायते। अत्र आकारस्य लोपः भवति। अनन्तरं पारिखे भवः इति विग्रहे तत्र वृद्धादकेकान्त खोपधात् इति सूत्रेण अत्र तत्र छ प्रत्ययः भवति। तेन पारिखीयः इति रूपं जायते। अत्र यः आकारस्य लोपः परिखा इत्यत्र जातः तस्य स्थानिभावः अत्र क्रियते चेत् तर्हि स्थानिभावस्य अत्र सत्यात् अत्र कार्यं न स्यात्। अर्थात् अत्र छ प्रत्ययः न स्यात्। फलतः एतदुदाहरणं भवति। तो एतत्र उबधा विषये पारिखीयः इति तत्र यतोहि अत्र यदा तत्र आकारस्य स्थानिवद्भावः आकारस्य लोपस्य यः स्थानिवद्भावः क्रियते तर्हि अत्र खकारः उपधायां नोपलभेत। तो वृद्धात् एकान्त खोपधात् अत्र खोपध इति परिखा पारिख इति शब्दः न स्यात्। मध्ये तत्र आकारस्य व्यवधानात् तेन अत्र छ प्रत्ययस्य प्राप्तिरेव न स्यात् इति कृत्वा अत्र स्थानिभावस्य निषेधाय अत्र एतस्य ग्रहणम् अत्र करणीयम्। भाष्यकारः एतस्य खण्डनं न कृतवान्। अनेन ज्ञायते एतदुदाहरणं तत्र भवितुमर्हति। अग्रे तत्र वार्तिके लिखितं वर्तते यदा क्वी लुगुपधा तत्र क्वी लुगुपधात् चंग पर निर्ह्रास। तो चंग पर निर्ह्रास इति विषय तथा चंग परे अत्र ह्रस्व विधान विषये तत्र चिन्तनं वर्तते। प्रयोगः अत्र दत्तः वर्तते अभिवदत् वीणां परिवादकेन परिवादकेन परिवादका वीणा वादका इत्यर्थः। तो वादितवन्तं प्रयोज्य अभिवदत् अत्र अभिवदत् वादयति इति वादयति अर्थात् वादि अत्र वद धातुः वर्तते। तत्र णिचि प्रत्यये सति वादि वादयति वीणां वादयति एवं रूपेण तत्र प्रयोगः भवति। तस्य लुङ् लकारे अविवदति इति रूपं जायते। अत्र किं जायते? अत्र एवमस्ति यत्र वद धातुः अत्र वादि इति धातुः वर्तते। लुङ् लकारः अडागमः
तिप् प्रत्ययः तत्र चिली भवति, चिली स्थाने तत्र चङ् भवति, तो वादि अवादितो इत्यवस्थायाम् अत्र णेर्लोपः जायते। तेन अनन्तरं तत्र द्वित्वादि अब्दुत्वाभ्यासादि कार्ये सति णौचङ्गुब्धा ह्रस्वः इति सूत्रेण ह्रस्वे कृते सति अविवदति इत्यादि रूपं सम्पद्यते। अत्र एतस्य रूपसिद्धिः न स्यात्। कथम्? अत्र णेर्लोपः यः वर्तते तस्य स्थानिवद्भावात् अत्र उपधात्वं न स्यात्, णौचङ्गुब्धा ह्रस्वत्वं न प्राप्नोति। तदर्थम् एतस्य गणना तत्र कृता वर्तते। भाष्यकारः कथयति न चैतदापि उपधात्वविधिं प्रति न स्थानिवदित्येव सिद्धम्। अर्थात् अत्र नपदान् द्विर्वचन हरे यलोप स्वरसवर्णस्वार दीर्घजश्चर विधिषु इति विषये यद्यपि तत्र उपधायाः ग्रहणं नास्ति, तथापि उपधात्वविधिं प्रति न स्थानिवत् यत् पूर्वमुक्तं वर्तते तत्रापि समाधानं स्यात्। तदा उच्यते विशेषतः एतद् वक्तव्यम्। अर्थात यत्र तद्विना न किमपि कार्यं सिद्धं भवति तद्विषये एतद् वक्तव्यं भवति। अत्र तथा नास्ति। क्व एतत्र विशेषतः एतद् वक्तव्यम् इति विषये क्व प्रत्ययविधौ, यत्र प्रत्ययविधानं वर्तते तत्र यथा अत्र पटयति लघयति अत्र वर्तते। पटयति लघयति कथं? पटु शब्दः पटुम् आचष्टे इति पटयति, एवमेव लघुम आचष्टे इति लघयति। अत्र णी प्रत्ययः जायते नामधातु प्रकरणे एतस्य चिन्तनं। तत्र नामधातु विषये यद्यपि चिन्तनं भवति किन्तु चुरादिगणे एव एतस्य विचारः तत्क्रोहि तदाचष्टे इति वार्तिक विगणसूत्र विषये तादृशः विचारः सञ्जातः। तो अत्र णी परे तत्र भवसंज्ञां जातम् उकारस्य अत्र लोपः भवति, टेर् लोपः जायते। अत्र इष्टवद्भावः भवति, णी इष्टवद्भावात् अत्र भवसंज्ञां जातायां टे इति सूत्रत्र लोपः भवति। तेन पटयति लघयति इति रूपं जायते। तो अत्र किं स्यात्? अत्रापि तत्र प्रत्ययविधौ विषये स्थानिवद्भावात् अत्र तत्र पठयति इति रूपं लघयति इति रूपं न भवितुमर्हति इति कृत्वा तत्र उपधात्वं प्रति अर्थात् अत्रापि तस्य अत्रापि स्थानिवद्भावात् स्थानिभावः ससत्वात् अत्र अत उपधा इति वृद्धिर्न भवति। यतोहि अन्यथा अत्र णी परे अत्र वृद्धि स्यात्, पाठयति लाघयति इति रूपं स्यात् किन्तु स्थानिभावः न भवति। तत्र अन्यथा किं स्यात्? अत्रापि स्थान उधा वृद्धिं प्रति अत्रापि स्थानिवद्भावस्य निषेधः स्यात्, तेन पठयति लघयति इति रूपस्य सिद्धिं न भवितुमर्हेत्। एवं रूपेण तदृशः विचारः सञ्जातः है। फलतः एतत् उदाहरणमपि न भवति, एतस्मिन् विषये तत्र चिन्तितं वर्तते। अनेन तत्र एवं तत्र एतदपि उदाहरणं भवितुमर्हसि, यतोहि यत्र उपधात्वं प्रति न स्थानवेत् इति विषये यत् चिन्तितं तस्मिन् विषये तत्र समाधानं दत्तं वर्तते। कुत्ते चोपसंख्यानं कर्तव्यम्। कुत्त विषये यथा अर्चयते इति अर्कः, मर्चयते इति मर्कः। अत्र अर्च धातोः मर्च धातोः अत्र कर्मणि घय प्रत्यय कृते सति अर्कः मर्कः इति रूपं निष्पद्यते। तो अत्रापि यः तत्र णी प्रत्ययः वर्तते तस्य स्थानिवद्भावात् तस्मिन् परे अत्र तत्र सूत्रं यः वर्तते अत्र तेन अत्र कुत्वं न स्यात्। चोकुः इति सूत्रेण कुत्वं न स्यात्। अत्र तत्र चजोको घृण्यतो इति सूत्रेण कुत्वं न स्यात् इति अत्र विचारः वर्तते। भाष्यकारः एतत् समाधानं वदति एतस्य नैतद् घयन्त, अर्थात् तत्र अर्कः शब्दः मर्कः शब्दः घयन्तः नास्ति। तर्हि औणादिकः एष कौ प्रत्ययः, अत्र कौ प्रत्ययः भवति, तस्मिन् आष्टमिकं कुत्वं वर्तते। अर्थात् चजोको घृण्यतो इति सूत्रं वर्तते तत् षष्ठाध्याये वर्तते, चोकुः इति सूत्रम् अष्टमाध्याये वर्तते। चोकुः इति सूत्रेण अत्र कुत्वं जायते, तेन अर्कः मर्कः इति भवति। फलतः अत्र एतत् उदाहरणं न भवितुमर्हति।
तदा उच्यते एतदपि नीचा व्यवधान न प्राप्नोति यथा स्थानिद्भावः स्यात् नीचः व्यवधानम् अत्रापि स्यात् फलतः अत्रापि चोक इति सूत्रस्य प्रवृत्तिर्न स्यात् तदा उच्यते पूर्वत्रा सिद्धे च पूर्वत्रा सिद्धे च न स्थानिवति वक्तव्यम् यतो यत्र अष्टमिकं कुत्वम् एतद्वर्तते फलतः पूर्वत्रा सिद्धेः विषयः अयं जायते पूर्वत्रा सिद्धस्य विषयः अयं जायते फलतः पूर्वत्रा सिद्धिः स्थानित्यनेन अस्थानयोद्भावस्य निषेधात् अत्र दोषः न भवति तत्र प्रश्नः भवति किं प्रयोजनम् अर्थात् पूर्वत्रा सिद्धे च न स्थानिवति इत्यस्य किं प्रयोजनं भवितुमर्हति तस्मिन् विषये भाष्यकारः कथयति प्रयोजनं क्षलोपः सलोपे अर्थात् अक्षालोपः सलोपे प्रयोजनम् तो सलोप अक्षालोपः इति सलोप विषये प्रयोजनं वर्तते कथं तत् अदुग्ध अदुग्धाः एतौ प्रयोगौ पूर्वौ अपि आगतौ स्तः तत्र यद्यपि कथनं वर्तते पुनः अत्र कथ्यते अत्र दुः प्रपूर्णे इति धातुः वर्तते तस्मात् लुङ् लकारः प्रथम पुरुषैकवचने तत्र त प्रत्ययः एवमेव मध्यम पुरुषैकवचने तत्र थास् प्रत्ययः अत्र अदुहता अदुहथास् इति जायते चिलि प्रत्ययः चिलि इत्य स्थाने शल उदादिनेट अक्सा इत्यनेन देतो हि तत्र शलन्तः शब्दः दुः धातुः वर्तते शलन्तः तस्मात् तत्र अक्स प्रत्ययः भवति अदुह सा त अदुह सा थास् लुगवा दुह दिह लुह गुहामात्मने पदे दन्ते इति सूत्रेण अत्र सः सकारस्य लोपः जायते अनन्तरं झसस्तोर्धोर्धा इति सूत्रेण अत्र तकारस्य थकारस्य अत्र थकारे दादिर्धातुर्घ इति सूत्रेण हकारस्य घकारे जस्त्वादिकारे कृते सति अदुग्ध अदुग्धाः इति रूपं जायते तो अत्र स्थानयुद्भावात् अत्र तत्र किं भवति अत्र लुग्रहणं न कर्तव्यं भवति कथं न कर्तव्यं भवति यतो हि तत्र झलो झल इति सूत्रेणैव तत्र सकारस्य लोपः स्यात् लुग्रहणम् अत्र आवश्यकं नास्ति एवं अत्र प्रयोजनं वर्तते अत्रापि पूर्वत्रा सिद्धेन स्थानवत् वक्तव्यम् इति सूत्र इति इत्यस्य अग्रे तत्र विचारः वर्तते दध आकार लोपः आदि चतुर्थत्वे प्रयोजनम् तत्र उच्यते कथं धत्से दध्वे धत्वम् धदसोसे चकारो न कर्तव्यो भवति अत्र धा धातु तो धत्ते दधाते दधते धत्से दधाते धद्वे तो अत्र धा धातोः अत्र मध्यम पुरुषैकवचने मध्यम पुरुष बहुवचने तत्र थास् प्रत्ययः त्वं प्रत्ययः तत्र अत्र शप भवति शपः श्लू जायते श्लौ इति निद्युत्ते सति धा धा दधा तत्र तत्र धत्से इति रूपं जायते तत्र चर्त्वे कृते सति एवं धद्वे तत्रापि ध ध इत्यवस्थायां तो धत्से धद्वे इति रूपं जायते अत्र एवमेव तत्र धद्वम् इति रूपमपि तो अत्र चकारस्य आवश्यकता न भवति आकार लोपः अत्र जायते आदि चतुर्थत्वे प्रयोजनं ततस्ततोश्च इति चकार लोप चकारः न कर्तव्यः भवति चकारः अत्र न करणीयः अर्थात् झषन्तत्वात् पूर्वेणैव सिद्धत्वात् अत्र चकारस्य आवश्यकता नास्ति इति कैयटः प्रतिपादितवान् एतस्य विषये तो अयमपि दोषः भवति तत्र अग्रे हलो यमामि यमि लोपे प्रयोजन इत्यापि भवति यथा आदित्यः इत्यत्र तत्र आदित्य शब्दात् आदिति शब्दात् पूर्वं तत्र ण्य प्रत्ययः भवति तेन आदित्य इति रूपं जायते अनन्तरम् आदित्य शब्दादपि दित्यादित्य पदात्युत्तरपदाण्यः इति सूत्रेण अत्र यदा ण्य प्रत्ययः भवति आदित्यो इत्यवस्थायां तत्र भवसंज्ञां जातां यकार घटकस्य अकारस्य लोपे
हलो यमामि यमि लोप इति सूत्रेण पूर्वस्य यमः लोपे कृते सति पुनः आदित्य इति शब्दः सिद्धः भवति। अत्रापि स्थानिवद्भावात् अकारस्य लोपस्य स्थानिवद्भावात् अत्र यकारस्य तत्र हलो यमि यकारस्य लोपः न भवेत्। तदर्थम् एतस्य आवश्यकता वर्तते स्थानिभावस्य निषेधनाय। अल्लोपनिलोपौ संयोगान्त प्रभृतिषु प्रयोजनम् इत्यपि भाष्यकार तत्र वार्तिककारः वदति। यथा पापच्यते इति पापक्तिः, याजते इति यायाष्टिः, पाचयते पाक्तिः, याजयते याष्टिः। किं तात्पर्यम्? अर्थात् यगन्तात् पापच्य धातुः पापच्यते इति पापक्तिः, यायज्यते इति यायाष्टिः, पाचयति इति पाक्तिः, याजयति इति याष्टिः। अत्र सर्वत्र इक्तिच् प्रत्यय अर्थात पापच्य इति धातु यदा इक्तिच् प्रत्ययः भवति तो पापच्य ति इति जायते। अत्र अतो लोपः इति सूत्रेण पापच्य घटकस्य यकार घटकस्य अकारस्य लोपः, अनन्तरं यकारस्य लोपः, पापच्ति इति भवति चोक् इति कुत्वे सति पापक्ति इति रूपम्। या याज्य या यज्य ति इत्यवस्थामस्तापि अतो लोपः इति रकारस्य लोपः, यकारस्य लोपः। अनन्तरम् अत्र भ्रश् इति सूत्रेण अत्र जकारस्थाने षकारे टकारष्टे कृते सति यायष्टिः इति रूपं जायते। एवमेव पापच्यते इत्यत्रापि पाचि इति धातोः अत्र तिच् प्रत्ययः, ऋण्यत्रिणीयः लोपः, चोकु इति कुत्वे सति पाक्तिः इति याजते। अत्र याजिति णेर् लोपः, अत्र चकारस्य ब्रस्विति सूत्रेण अत्र षकारः, ष्टोत्वं याष्टिः एवं रूपेण साधुत्व प्रकारः। अत्र पापक्तिः इत्यत्र यकार घटकस्य हकारस्य लोपः, तस्य स्थानिभावात् अत्र पापक्तिः रूपं न सिद्धेत्, याष्टिः न सिद्धेत्। अत्र णेर् लोपस्य स्थानिवद्भावात् पाक्तिः याष्टिः इति न सिद्धेत्। तदर्थम् अत्र एतेषां ग्रहणं करणीयम्, यत्र तत्र एतत् कार्यं प्रति स्थानिद्भावस्य निषेधः भवति। एवं दुर्वचनादीनि च न पठितव्यानि भवन्ति, पूर्वत्रा सिद्धेनैव सिद्धानि भवन्ति। अर्थात् दुर्वचनादीनि यत्र यानि कार्याणि सन्ति तानि अपि पठितव्यानि सन्ति, यतोहि पूर्वत्रा सिद्धेनैव तेषां सिद्धिः भवति। भाष्यकारः पृच्छति किम् अविशेषेण, अर्थात् कुत्रापि न पठनीयम् एतत्। भाष्यकारः कथयति नेत्याह, न एवं नास्ति, तर्हि किं वर्तते? अत्र अर्थात् सार्वत्रिकम् एतत् नास्ति, केवलं दुर्वचनादीनि च न पठितव्यानि भवन्ति, पूर्वत्र सिद्धेनैव सिद्धानि भवन्ति। अर्थात् पूर्वत्र सिद्धम् इति वचनेनैव अत्र स्यात् दुर्वचनादीनि अत्र न पठितव्यानि भवन्ति। दुर्वचनादीनि इत्यस्य किं तात्पर्यम्? अर्थात् न पदान्त दुर्वचन वरे, तो न पदान्त इत्यस्य कथनं तु आवश्यकं भवति। दुर्वचन वरे यलोप स्वर सवर्णानुस्वार दीर्घस्य विधिषु तो दुर्वच एतेषां पठनम् आवश्यकं नास्ति। कथं? पूर्वत्रा सिद्धेनैव तेषाम् असिद्धत्वात् तत्र स्थानिभावस्य स्वयमेव तत्कार्यं सिद्धं भवति। अत्र दुर्वचन वरे इत्यस्य ग्रहणं न करणीयम् इति वार्तिककारः पठति। तदा कथ्यते किं विशेषेण नेत्या, अर्थात् सामान्यतया सर्वेषां निषेधः कथनीयः। तदा उच्यते एवं नास्ति, केवलं दुर्वचनस्यैव निषेधः भवति। यतोहि भाष्यकारः कथयति यद्यपि दुर्वचनादीनि कथनीयं तथापि वरे यलोप स्वर वर्चम्, अर्थात वरे विषये यलोप विषये स्वर विषये तो तत्र ग्रहणं करणीयमेव। तर्हि किम् अवशिष्टं जायते? तो वरे यलोप स्वर सवर्ण स्वर तो सवर्णानुस्वार दीर्घजश्च एतेषां ग्रहणं न करणीयम् इत्यर्थः। तो वरे यलोप स्वरं वर्जयित्वा, अत्र
तस्य लोपः संयोगादिलोपलत्वणत्वेषु। तो तस्य एतस्य लक्षणस्य दोषः संयोगादिलोप लत्वणत्वेषु, अर्थात संयोगादिलोप विषये लत्व विषये णत्व विषये। संयोगादिलोपः इति कुत्र वर्तते? जैसे काक्यर्थम वास्यर्थम। अत्र काक्यर्थम वास्यर्थम कथं वर्तते? अत्र काकी अर्थम वासी अर्थम अत्र यणि सति काक्यर्थम वाक्यर्थम भवति। अत्र यणि सति क यः वर्तते द्वितीयः कः सत्संयोगादौ वर्तते स्को संयोगादिरन्त इति सूत्रेण अत्र ककारस्य वास्यर्थम इत्यत्र सकारस्य लोपः प्राप्नुयात्। यदा स्थाने भावः क्रियते तदा अयं दोषः न भवति। अतः अत्र दोषः भवति स्थानीय भावेन। तो स्थानीय भाव तत्र स्थानीय भावस्य निषेधः चेत् स्यात् तर्हि संयोगादिलोपः स्यात् इत्यर्थः। तो एतस्मिन् विषये न लोप इति सूत्रस्य प्रवृत्तिर्न विजायते, न पदान्त दुर्वचन इत्यस्य प्रवृत्तिर्न। एवम् एव तत्र निर्गालत्व विषये निर्गार्यते निर्गाल्यते। अत्र अच विभाषे इत्यनेन विकल्पेन रेफः भवति। अत्रापि एवं तत्र स्थानीय भावः चेत् स्यात् तर्हि अत्रापि किं स्यात्? अत्र निर्गार्यते निगाल्यते अत्र लत्वं न स्यात्। अत्र लत्वविधानाय तत् आवश्यकं जायते। एवं णत्व विषये अपि तथा वर्तते। माश बपनी व्रीहि बपनी अत्रापि प्रातिपदिकान्तस्य इति णत्वं प्राप्नोति, किन्तु न पदान्त इति तत्र णत्वं प्राप्नोति, तस्यापि निषेधः तत्र स्थानिभावे तस्य तत्र णत्वस्य प्राप्तिर्न स्यात्। फलतः अत्र णत्वविधानाय स्थानिभावस्य अत्रापि आवश्यकता वर्तते। तो एवं एतानि प्रयोजनानि अत्र दत्तानि सन्ति, येषां तत्र दोषः भवति। फलतः न पदान्त इति सूत्रस्य एतस्मिन् विषये प्रवृत्तिर्नैव जायते। इत्थम् अद्य न पदान्त निर्वचन इति सूत्रम् अपि पूर्णतां गच्छति। अग्रे तत्र निर्वचने सूत्रं वर्तते, यतोहि तस्य व्याख्यानं भिन्नतया वर्तते इति कृत्वा अत्रैव विरामः करणीयः। श्वः अष्टमी भविता, अतः परश्वः निर्वचने सूत्रविषये पाठः भविष्यति। साम्प्रतम् अद्य विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।